Welcome to learning the Bhagavad Gita, chapter 2, text number 19 through 36. Gita Dhyan Vandan. Om Partaya Pratibodhitam Bhagavata Narayane Swayam Vyasena Gratita Purana Munina Madhye Mahabharatam Advaitamritavarshiniം Bhagavatim Ashtadasādhyayini Mambatvam Anusandadami Bhagavad Gite Bhave Dvaishinam Yam Brahma Varunendra Rudra Maruta Stunvanti Divestave Vede Sanghapada Kramopanishadai Gayantiyam Samagaha Dhyanavasti Tadadgatena Manasa Pashyantiyam Yogino Yashyantana Vidu Sura Suragana Devaya Tasmai Namaha. Chapter 2, text number 19. Ya enam vitti hantaram. Ya enam vitti hantaram. Ya enam vitti hantaram. Yaschainam manyate hatam. Yaschainam manyate hatam. Ya enam vitti hantaram. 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 Yaschainam manyate hatam. Ubau to na vijanito. Ubau to na vijanito. Nayam hanti na hanyate. Nayam hanti na hanyate. Ubau to na vijanito. Nayam hanti na hanyate. Ubau to na vijanito. Nayam hanti na hanyate. Ubau to na vijanito. Nayam hanti na hanyate. Ya enam vitti hantaram. Yaschainam manyate hatam. Ubau to na vijanito. Nayam hanti na hanyate. Ya enam vitti hantaram. Yaschainam manyate hatam. Ubau to na vijanito. Nayam hanti na hanyate. Ya enam vitti hantaram. Yaschainam manyate hatam. Ubau to na vijanito. Nayam hanti na hanyate. Verse number 20. न जायते म्रियते वा कदाचिन. न जायते म्रियते वा कदाचिन. नायं भूत्वा भविता वा न भूयः. नायं भूत्वा भविता वा न भूयः. न जायते म्रियते वा कदाचिन. नायं भूत्वा भविता वा न भूयः. न जायते म्रियते वा कदाचिन. नायं भूत्वा भविता वा न भूयः. न जायते म्रियते वा कदाचिन. नायं भूत्वा भविता वा न भूयः. न जायते म्रियते वा कदाचिन.
नायं भूत्वा भविता वा न भूयः। अजो नित्यः शाश्वतोऽयं पुराणो, अजो नित्यः शाश्वतोऽयं पुराणो, न हन्यते हन्यमाने शरीरे, न हन्यते हन्यमाने शरीरे। अजो नित्यः शाश्वतोऽयं पुराणो, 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 न हन्यते हन्यमाने शरीरे। न जायते म्रियते वा कदाचिन्, नायं भूत्वा भविता वा न भूयः। अजो नित्यः शाश्वतोऽयं पुराणो, न हन्यते हन्यमाने शरीरे। न जायते म्रियते वा कदाचिन्, नायं भूत्वा भविता वा न भूयः। अजो नित्यः शाश्वतोऽयं पुराणो, न हन्यते हन्यमाने शरीरे। न जायते म्रियते वा कदाचिन्, नायं भूत्वा भविता वा न भूयः। अजो नित्यः शाश्वतोऽयं पुराणो, न हन्यते हन्यमाने शरीरे। वर्ष नंबर 21। वेदा विनाशिनं नित्यं, वेदा विनाशिनं नित्यं, वेदा विनाशिनं नित्यं, य एनम् अजम् अव्ययम्, य एनम् अजम् अव्ययम्। वेदा विनाशिनं नित्यं, य एनम् अजम् अव्ययम्। वेदा विनाशिनं नित्यं, य एनम् अजम् अव्ययम्। वेदा विनाशिनं नित्यं, य एनम् अजम् अव्ययम्। कथं स पुरुषः पार्थ, कथं स पुरुषः पार्थ, कथं स पुरुषः पार्थ, कं घातयति हन्तिकम्, कं घातयति हन्तिकम्। कथं स पुरुषः पार्थ, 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 कं घातयति हन्तिकम्। वेदा विनाशिनं नित्यं, य एनम् अजम् अव्ययम्। कथं स पुरुषः पार्थ, कं घातयति हन्तिकम्। वेदा विनाशिनं नित्यं, य एनम् अजम् अव्ययम्। कथं स पुरुषः पार्थ, कं घातयति हन्तिकम्। वेदा विनाशिनं नित्यं, य एनम् अजम् अव्ययम्। कथं स पुरुषः पार्थ, कं घातयति हन्तिकम्। वर्ष नंबर 22। वासांस्ति जीर्णानि यथा विहाय, वासांस्ति जीर्णानि यथा विहाय, नवानि गृह्णाति नरोपराणि, नवानि गृह्णाति नरोपराणि। वासांसि जीर्णानि यथा विहाय, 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 नवानि गृह्णाति नरोपराणि। तथा शरीराणि विहाय जीर्णानि
तथा शरीराणि विहाय जीर्णानि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि अन्यानि संयाति नवानि देहि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि वर्ष नंबर 23 नैनं छिन्दन्ति शस्त्राणि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः नैनं दहति पावकः नैनं छिन्दन्ति शस्त्राणि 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 नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न चैनं क्लेदयन्त्यापो न चैनं क्लेदयन्त्यापो न शोषयति मारुतः न शोषयति मारुतः न चैनं क्लेदयन्त्यापो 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 न शोषयति मारुतः नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः वर्ष नंबर 24 अच्छेद्योयम् अदाह्योयम् अच्छेद्योयम् अदाह्योयम् अच्छेद्योयम् अदाह्योयम् अक्लेद्यो शोष्य एव च अक्लेद्यो शोष्य एव च अक्लेद्यो शोष्य एव च अच्छेद्योयम् अदाह्योयम् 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 अक्लेद्यो शोष्य एव च नित्यः सर्वगतः स्थाणुर् नित्यः सर्वगतः स्थाणुर् नित्यः सर्वगतः स्थाणुर्
अचलोऽयं सनातनः अचलोऽयं सनातनः नित्ययः सर्वगतस्ताणुर् अचलोऽयं सनातनः नित्यः सर्वगतस्ताणुर् अचलोऽयं सनातनः नित्ययः सर्वगतस्ताणुर् अचलोऽयं सनातनः अच्छेद्योऽयम् अदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्ताणुर् अचलोऽयं सनातनः अच्छेद्योऽयम् अदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्ययः सर्वगतस्ताणुर् अचलोऽयं सनातनः अच्छेद्योऽयम् अदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्ययः सर्वगतस्ताणुर् अचलोऽयं सनातनः। वर्स नंबर 25। अव्यक्तोऽयम् अचिन्त्योऽयम् अव्यक्तोऽयम् अचिन्त्योऽयम् अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयम् उच्यते अविकार्योऽयमुच्यते अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयमुच्यते अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयमुच्यते अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि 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 तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते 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 तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि। वर्स नंबर 26 चैप्टर 2। अत केनं नित्यजातम् अत चैनं नित्यजातम् अत चैनं नित्यजातम् नित्यं वा मन्यसे मृतम् नित्यं वा मन्यसे मृतम् अत चैनं नित्यजातम् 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 नित्यं वा मन्यसे मृतम् तथापि त्वं महाबाहो तथापि त्वं महाबाहो नैवं शोचितुमर्हसि नैवं शोचितुमर्हसि तथापि त्वं महाबाहो
नैवं शोचितुमर्हसि तथापि त्वं महाबाहो नैवं शोचितुमर्हसि तथापि त्वं महाबाहो नैवं शोचितुमर्हसि तथापि त्वं महाबाहो नैवं शोचितुमर्हसि अतः चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि अत चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि अत चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। टेक्स्ट नंबर 27। जातस्य हि ध्रुवो मृत्युर् जातस्य हि ध्रुवो मृत्युर् ध्रुवं जन्म मृतस्य च ध्रुवं जन्म मृतस्य च जातस्य हि ध्रुवो मृत्युर् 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 ध्रुवं जन्म मृतस्य च तस्मात् परिहार्यर्थे न त्वं शोचितुमर्हसि न त्वं शोचितुमर्हसि तस्मात् परिहार्यर्थे न त्वं शोचितुमर्हसि तस्मात् परिहार्यर्थे न त्वं शोचितुमर्हसि तस्मात् परिहार्यर्थे न त्वं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर् ध्रुवं जन्म मृतस्य च तस्मात् परिहार्यर्थे न त्वं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर् ध्रुवं जन्म मृतस्य च तस्मात् परिहार्यर्थे न त्वं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर् ध्रुवं जन्म मृतस्य च तस्मात् परिहार्यर्थे न त्वं शोचितुमर्हसि। वर्स नंबर 28। अव्यक्ता दीनि भूतानि अव्यक्ता दीनि भूतानि व्यक्तमद्यानि भारत व्यक्तमद्यानि भारत अव्यक्ता दीनि भूतानि व्यक्तमद्यानि भारत अव्यक्ता दीनि भूतानि व्यक्तमद्यानि भारत अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्त निधनान्येव अव्यक्त निधनान्येव अव्यक्त निधनान्येव तत्र का परिदेवना तत्र का परिदेवना अव्यक्त निधनान्येव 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 तत्र का परिदेवना अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्त निधनान्येव तत्र का परिदेवना अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्त निधनान्येव
तत्र का परिदेवना। अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत, अव्यक्त निधनान्येव तत्र का परिदेवना। वर्ष नंबर 29। आश्चर्यवत् पश्यति कश्चिदेनम्। आश्चर्यवत् पश्यति कश्चिदेनम्। आश्चर्यवत् वदति तथैव चान्यः। आश्चर्यवत् वदति तथैव चान्यः। आश्चर्यवत् पश्यति कश्चिदेनम्। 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 आश्चर्यवत् वदति तथैव चान्यः। आश्चर्यवच्चैनम् अन्यः शृणोति। आश्चर्यवच्चैनम् अन्यः शृणोति। श्रुत्वाप्येनं वेद न चैव कश्चित्। श्रुत्वाप्येनं वेद न चैव कश्चित्। आश्चर्यवच्चैनम् अन्यः शृणोति। श्रुत्वाप्येनं वेद न चैव कश्चित्। आश्चर्यवच्चैनमन्यः शृणोति। श्रुत्वाप्येनं वेद न चैव कश्चित्। आश्चर्यवच्चैनमन्यः शृणोति। श्रुत्वाप्येनं वेद न चैव कश्चित्। आश्चर्यवत् पश्यति कश्चिदेनम्। आश्चर्यवदति तथैव चान्यः। आश्चर्यवच्चैनम् अन्यः शृणोति। श्रुत्वाप्येनं वेद न चैव कश्चित्। आश्चर्यवत् पश्यति कश्चिदेनम्। आश्चर्यवत् वदति तथैव चान्यः। आश्चर्यवच्चैनमन्यः शृणोति। श्रुत्वाप्येनं वेद न चैव कश्चित्। आश्चर्यवत् पश्यति कश्चिदेनम्। आश्चर्यवत् वदति तथैव चान्यः। आश्चर्यवच्चैनमन्यः शृणोति। श्रुत्वाप्येनं वेद न चैव कश्चित्। वर्ष नंबर 30। देहि नित्यम् अवध्योऽयम्। देहि नित्यम् अवध्योऽयम्। देहि नित्यम् अवध्योऽयम्। देहे सर्वस्य भारत। देहे सर्वस्य भारत। देहि नित्यम् अवध्योऽयम्। देहे सर्वस्य भारत। देहि नित्यम् अवध्योऽयम्। देहे सर्वस्य भारत। देहि नित्यम् अवध्योऽयम्। देहे सर्वस्य भारत। तस्मात् सर्वाणि भूतानि। तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। न त्वं शोचितुमर्हसि। तस्मात् सर्वाणि भूतानि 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 न त्वं शोचितुमर्हसि। देहि नित्यम् अवध्योऽयम्। देहे सर्वस्य भारत। तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि।
देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। वर्ष नंबर 31। स्वधर्मम् अपि चावेक्ष्य स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि न विकम्पितुमर्हसि स्वधर्ममपि चावेक्ष्य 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 न विकम्पितुमर्हसि। धर्म्याद्धियुद्धात् श्रेयोन्यत् धर्म्याद्धियुद्धात् श्रेयोन्यत् धर्म्याद्धियुद्धात् श्रेयोन्यत् क्षत्रियस्य न विद्यते क्षत्रियस्य न विद्यते धर्म्याद्धियुद्धात् श्रेयोन्यत् क्षत्रियस्य न विद्यते धर्म्याद्धियुद्धात् श्रेयोन्यत् क्षत्रियस्य न विद्यते धर्म्याद्धियुद्धात् श्रेयोन्यत् क्षत्रियस्य न विद्यते स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याद्धियुद्धात् श्रेयोन्यत् क्षत्रियस्य न विद्यते स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याद्धियुद्धात् श्रेयोन्यत् क्षत्रियस्य न विद्यते स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याद्धियुद्धात् श्रेयोन्यत् क्षत्रियस्य न विद्यते। वर्ष नंबर 32। यद्रच्छया चोपपन्नम यद्रच्छया चोपपन्नम स्वर्गद्वारमपावृतम स्वर्गद्वारमपावृतम यद्रच्छया चोपपन्नम स्वर्गद्वारमपावृतम यद्रच्छया चोपपन्नम स्वर्गद्वारमपावृतम यद्रच्छया चोपपन्नम स्वर्गद्वारमपावृतम यद्रच्छया चोपपन्नम स्वर्गद्वारमपावृतम सुखिनः क्षत्रियाः पार्थ सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धम ईदृशम लभन्ते युद्धम ईदृशम सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धम ईदृशम सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम यदृच्छया चोपपन्नम स्वर्गद्वारम अपावृतम सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धम ईदृशम यदृच्छया चोपपन्नम स्वर्गद्वारमपावृतम सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम यदृच्छया चोपपन्नम स्वर्गद्वारमपावृतम सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम। वर्ष नंबर 33। अतः चेत्त्वम् इमं धर्म्यम्
अतचेत्त्वम् इमं धर्म्यं संग्रामं न करिष्यसि, संग्रामं न करिष्यसि। अतचेत्त्वम् इमं धर्म्यं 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 संग्रामं न करिष्यसि। ततः स्वधर्मं कीर्तिं च, ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि, हित्वा पापमवाप्स्यसि। ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि। ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि। ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि। अतचेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि। ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि। अतचेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि। ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि। अतचेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि। ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि। वर्स नंबर 34। अकीर्तिं चापि भूतानि, अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम्, कथयिष्यन्ति ते व्ययाम्। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम्। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम्। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम्। संभावितस्य चाकीर्तिर्, संभावितस्य चाकीर्ति, संभावितस्य चाकीर्तिर् मरणादतिरिच्यते, मरणादतिरिच्यते। संभावितस्य चाकीर्तिर् मरणादतिरिच्यते। संभावितस्य चाकीर्तिर् मरणादतिरिच्यते। संभावितस्य चाकीर्तिर् मरणादतिरिच्यते। अकीर्तिर्चापि भूतानि कथयिष्यन्ति ते व्ययाम्। संभावितस्य चाकीर्तिर् मरणादतिरिच्यते। अकीर्ति चापि भूतानि कथयिष्यन्ति ते व्ययाम्। संभावितस्य चाकीर्तिर् मरणादतिरिच्यते। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम्। संभावितस्य चाकीर्तिर् मरणादतिरिच्यते। वर्स नंबर 35। भयाद्रणादुपरक्तम्, भयाद्रणादुपरक्तम्, भयाद्रणादुपरक्तम् मंस्यन्ते त्वां महारथाः, मंस्यन्ते त्वां महारथाः। भयाद्रणादुपरक्तम् मंस्यन्ते त्वां महारथाः। भयाद्रणादुपरक्तम् मंस्यन्ते त्वां महारथाः। भयाद्रणादुपरक्तम् मंस्यन्ते त्वां महारथाः। येषां च त्वं बहुमतो, येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम्, भूत्वा यास्यसि लाघवम्। येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम्। येषां च त्वं बहुमतो
भूत्वा यास्यसि लाघवम् ईशां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् ईशां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् भयाद्रनादुपदत्तं मंस्यन्ते त्वां महारथाः ईशां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् भयाद्रनादुपदत्तं मंस्यन्ते त्वां महारथाः ईशां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् भयाद्रनादुपदत्तं मंस्यन्ते त्वां महारथाः ईशां च त्वं बहुमतो भूत्वा यास्यसि लाघवम्. Verse number 36. अवाच्यवादांश्च बहून् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः वदिष्यन्ति तवाहिताः अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् ततो दुःखतरं नु किम् निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम्. ओम नमो भगवते वासुदेवाय. ओम नमो भगवते वासुदेवाय. ओम नमो भगवते वासुदेवाय. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे.